श्री विष्णु शतनाम स्तोत्रम। श्री गणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दन हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रम त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशीसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजं हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद् वैष्णवनो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवे नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्री विष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्री विष्णु शतनाम स्तोत्रम। श्री गणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दन हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रम त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशीसूदनं वरेण्यं वरदं विष्णु
मानन्दं वासुदेवजम् हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद् वैष्णवनो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवामलक्षसहस्राणि मुक्तिभागी भवे नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्रीविष्णुशतनामस्तोत्रम्। श्रीगणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजं हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद् वैष्णवनो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च
गवामलक्ष्यसहस्राणि मुक्तिभागी भवे नरा अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवा। इति श्रीविष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्रीविष्णुशतनामस्तोत्रम्। श्रीगणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजं हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैश्वनो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवामलक्ष्यसहस्राणि मुक्तिभागी भवे नरा अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवा। इति श्रीविष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्रीविष्णुशतनामस्तोत्रम्। श्रीगणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं
भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशीसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजम् हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैश्वं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद् वैश्वनो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवे नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्रीविष्णुशतनाम स्तोत्रम्। श्रीगणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशीसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजम् हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैश्वं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय
स भवेद वैश्वनो नरा सर्वपाप विशुद्धात्मा विष्णु सायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवे नरा अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवा इति श्री विष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्। श्री विष्णुशतनाम स्तोत्रम। श्री गणेशाय नमः। वासुदेवं श्रीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तं जं व्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोदरं देवं भूधरं भुवनेश्वरं बेतारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिनन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शिरीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वासुदेवजं हिरण्यारेतसंदीपं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्ययुत्सम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेशनं ज्योतिरूपं रूपं च सर्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थलं चलं ज्ञानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैश्वं खलु पापहम् व्यासेन कथितं पूर्व सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय स भवेद वैश्वनो नरा सर्वपाप विशुद्धात्मा विष्णु सायुज्यमाप्नुयात् चन्द्राय सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवे नरा अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवा इति श्री विष्णुपुराणे विष्णुशतनामस्तोत्रं सम्पूर्णम्।